विशेषण भूमि बल वल्लभ विचित्रते जम्बुवृक्ष कुशकुञ्ज शाकसनमणि पुष्करक्ष सप्तति मन्यते इन्द्रभण्ड ताम्रभण्ड भवति खण्ड नागभण्ड शून्यखण्ड गन्धर्वखण्ड इक्षुखण्ड भरतखण्ड नवखण्डात्मिके महासर्वः 50 कोटि जन विस्तीर्ण भूमण्डले सुमेरु निषद हेमकुट हिमविद्या सदाचलानं हरिवरस किंपुरुष मातुलंग परिजातादि सप्तकुट पर्वत विदिते भारतवर्षे प्रजापति क्षेत्रे दण्डकारण्ये चम्पकारण्ये नैमिषारण्ये कम्यकारण्ये इक्षुकारण्ये बदरिकारण्य एकाम्रारण्य ब्रह्मारण्य पुण्यरण्यादि नवारण्य दुते महाभूममध्यरेखा पूर्वकीर्तिविभागे नवसहस्रजना विस्तृते मेरुदक्षिणदिग्भागे श्रीशैलश्रीशानदिग्भागे गङ्गा गोदावर्जुनमध्यदेशे सकल जगदसुपराप्यते जीवनब्रह्मण प्रथम परार्थे पञ्चाशततमगे प्रथममासे प्रथमदिवसे द्वितीयजामे तृतीय मुहूर्ते स्वयंभुवस्वराजिष उत्तम तामस दैवता चक्षुषा वैवस्वत सावर्णि सावर्णि ब्रह्म सावर्णि धर्म सावर्णि रुद्र सावर्णि देव सावर्णि इंद्र सावर्णा वर्तमान षण्णवताष्टशतमे वैवस्वतमनन्तरे सप्तविंशतमे महाजुगे गताजुगानां त्रिशत संख्या अष्टाविंशति सहस्रान्युत सप्तदशलक्षपते कृताजुगे सर्ववती सहस्रान्युत द्वादशलक्षावते त्रेताजुगे चतुष्षष्टि सहस्रान्युत दशलक्षावते द्वापरजुगे द्वात्रिंशत् सहस्रान्युत चतुर्लक्षावते कलिजुगे वर्तमान काले भगवताब्दे नवमे बौद्धवतारे शालिवाहनात्मिके प्रभवादि षष्टि संवरण मध्ये वर्तमान संवत्सरस्य उत्तरायणे ग्रीष्म ऋतौ वैशाखमासि कृष्णपक्षे अद्य प्रतिपद्यं गतौ द्वितीयां तिथौ बृहस्पतिवासरे विशाखा नामके नक्षत्रे मेषराशि तुलराशि चन्द्रमासि मंगलतास्थान भौमादि ग्रह जगणगण मरण मुहूर्तकं सुखे सुगुण विधि विशेषण विशिष्टायां शुभ पुण्यतिथौ यः पृथिव्यां जम्बूद्वीपे भारतवर्षे उत्कलदेशे विरजा पुरुषतमन्त्रालये गरुडदक्षिणतमहद्रुतत ब्राह्मी नद्यां दक्षिणेतरदेवसन्निधौ संभसवत्र श्रीमान् शङ्कर्षण दास तस्य धर्मपुत्री सुकान्तिरस्य सुकुमार विरमण तथा जगत्से वादे सर्वे संग्रामवासिनः सर्वे संगतिपदनानमस्मदिष्टदेव महावीर हनुमत देव सन्निधौ एकदेव सव्या।